अधीतस्य शास्त्रस्य परिरक्षणार्थं सूक्ष्मार्थानां विज्ञानार्थं कृतभूरिपरिश्रमेभ्यः पण्डितेभ्यः मार्गनिर्देशनस्य च अवाप्त्यर्थं वाक्यार्थसभाः वर्धिष्णूनां छात्राणाम् अत्यन्तम् उपकाराय भवन्ति। अत एव शास्त्रप्रभायां पण्डितप्रवराणाम् अध्यापकानाम् एवं छात्राणामपि तत्र वाक्यार्थाः आयोज्यन्ते। तत्र अस्याः सभायाः आयोजने कार्यनिर्वहणे च प्रोत्साहितवद्भ्यः कुलगुरुभ्यः श्रीश्रीनिवासवरखेडीमहाभागेभ्यः कुलसचिवेभ्यः एवं गुरुकुलस्य प्रधानाचार्येभ्यः राघवेन्द्रभट्टमहाभागेभ्यः एवमेव परिसरप्रमुखसञ्चालिकाभ्यः कविताहूलेमहाभागाभ्यः एवम् अन्येभ्यः अपि संकायप्रमुखेभ्यः विभाग अध्यक्षेभ्यः अध्यापकेभ्यश्च मदीयं कार्तज्ञ्यं विनिवेद्य सभाम् आरब्धुं कुलगुरूणाम् अनुमतिं प्रार्थये। तत्र आदौ वैदिकमङ्गलाचरणेन इयं सभा आरभ्यते। तत्र व्याकरणविभागस्य सहायाचार्याः कार्तिकभागवतमहाभागाः वैदिकमङ्गलाचरणं विधातुं प्रार्थ्यन्ते। कार्तिक् सर्। ॐ यश्छन्दसा मृषभो विश्वरूपः छन्दोभ्योऽध्यमृता आत्सम्बभूव समेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय हरिः ओम्। आचार्याः श्री श्रीनिवासवरखेडी महाभागाः प्रार्थ्यन्ते यत् ते सभाध्यक्षपदवीम् अलङ्कृत्य स्वीय अध्यक्षसम्भाषणेन यदि समयः आचार्याणाम् अस्ति चेत् किञ्चित् आदर्शवाक्यार्थवत् अल्पः कश्चन वाक्यार्थः यदि विधातुं शक्यते चेत्, यदि आचार्याणाम् आनुकूल्यम् अस्ति चेदेव, यतः ते अत्यन्तं कार्यभराः कार्यरताः इति ज्ञायते, तथापि यदि ते किञ्चित् आदर्शरूपेण यदि छात्राणां कृते किञ्चित् वाक्यार्थवदपि किञ्चित् विधातुं शक्यते चेत् वयं कृतज्ञाः भवेम। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। तपस्वाध्याय शुश्रूषा कृष्णपूजा रतं मुनिम् तपस्वाध्याय शुश्रूषा कृष्णपूजा रतं मुनिम् इष्टदं कष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। भवति यदनुभावात् एडमूकोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्राज्ञमूलिः सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। सर्वेभ्यः युद्धद्वरेभ्यः मदीयाः प्रणामाः। अस्य वर्षस्य वाक्यार्थसदसः अद्य अनेन सब्देस्कमाध्यमेन आरम्भः सञ्जायते इति तदर्थं कृतश्रमान् सर्वानपि विदुषः विशिष्य जम्मलदक श्रीनिवासशर्मणे अहं श्रीनिवासशर्माणं विशिष्य अहम् अभिनन्दामि।
कोऽपि कार्यक्रमः विघ्नाः सन्ति इति हेतोः न स्थगितः भवेत्। बहुवर्षेभ्यः प्रचाल्यमानः अयं कार्यक्रमः अस्माकं नैकैः शास्त्रविद्भिः आचार्यैः प्रवर्तितोऽयं कार्यक्रमः प्रगतवर्षेषु आचार्य शिवरामभट्टेन निरन्तरं प्रचालितोऽयं कार्यक्रमः गतवर्षेषु अपि अनुवर्तितः अस्मिन् वर्षे पुनरारभ्यते इति महतः प्रमोदस्य विषयः। सत्यं शास्त्रज्ञानपरम्परायाः रक्षायै बहवः उपक्रमाः विद्यन्ते, यथा शास्त्रवाक्यानां धारणं, न कण्ठे धारणम् इति मस्तिष्के धारणम् इत्युच्यते। बालान् यद्यपि वयं कण्ठस्थीकरणं करणीयमिति बालान् वदेम, परन्तु कण्ठस्थीकरणं न, अपि तु बुद्धौ करणम्, एवञ्च बुद्धौ वाक्यानां ग्रहणं, धृतानां वाक्यानां सम्यक् अर्थोपपादनम्, अर्थस्य उपपादनात् परं विवरणात् परं तस्य अर्थस्य पूर्वपक्षाणां निवारणम्, एवं सिद्धान्तीकृतस्य अर्थस्य समर्थितस्य अर्थस्य पुनः प्रतिपादनं, तस्यैव अन्यमुखेन वादमुखेन उपस्थापनम् इत्येवं रूपेण नानाक्रमैः शास्त्रार्थप्रशिक्षणं दीयते। यद्यपि ग्रन्थाध्ययनक्रमेण प्रकरणानाम् अध्ययनं छात्रेषु कार्यते, तदनन्तरं शनैः शनैः सूत्रभाष्यादिक्रमेणापि शास्त्राध्ययनं भविष्यति, तथापि निष्कृष्टशास्त्रार्थः कदाचित् हृदि न तिष्ठति। निष्कृष्टः अस्मिन् विषये शास्त्रकारस्य अस्य दर्शनस्य कोऽभिप्रायः शास्त्रान्तरेण पूर्वपक्षे क्रियमाणे तस्य समर्थनं कथं करणीयम् इत्यादयो विषयाः यथा ग्रन्थं नोपलभ्यन्ते, कदाचित् ग्रन्थेषु क्वचित् क्वचित् उपलभ्यन्ते, परन्तु नूतनाः पूर्वपक्षाः यदा उपतिष्ठन्ति तदा तेषां पूर्वपक्षाणां निवारणं कथं करणीयम् इति शास्त्ररताः शास्त्रज्ञाः अपि विद्वांसः सम्भ्रान्ताः भवन्ति। अत एव पाठकाः शास्त्रज्ञाः बहवः वाक्यार्थविद्यायां कुशलाः भवन्ति इति नास्ति, एवञ्च शास्त्रार्थः एका कला, तत्र प्रत्युत्पन्नमतिरपेक्षते, प्रतिभा काचिदपेक्षते। अतः एतादृशेषु प्रशिक्षणदानेन विक्षिप्तानां विषयाणां सङ्ग्रहणपूर्वकं सङ्गृहीतानां विषयाणां यथाक्रमं शास्त्रपद्धत्या प्रतिपादनं, प्रतिपादितानामर्थानां समर्थनं, युक्तिभिः समर्थनं, प्रमाणैः समर्थनं, समर्थितानाम् अर्थानाञ्च संक्षेपेण निरूपणम्, एतत् सर्वं शास्त्रपद्धत्या प्रशिक्षणीयं भवति। तस्मात् ग्रन्थक्रमेण पाठनम् अन्यत्, एवं रूपेण हृदि मनसि कृतानां विषयाणां प्रतिपादनम् अन्यत्। अतः एव अस्माकं पारम्परिकपद्धत्यां गुरुकुलेषु च पाठशालासु च प्रादोशिकसभासु छात्राः इमां कलां पाठ्यन्ते। वस्तुतः तत्र प्रशिक्षणं न भवति, छात्राणां यथा नदीतरणं प्रवाहे तरणं यदस्ति तदर्थं कक्षासु उपदेशमात्रेण छात्राः परिणताः न भवन्ति, नद्यां वा प्रवाहे वा ते निपातनीयाः भवन्ति, तथा निपतिताः सन्तः स्वयमेव तरणं ते अभ्यस्यन्ति।
एवमेव खलु शुनक शिशवोपि तरणादिकं जानन्ति एवमेव शास्त्रार्थकलायामपि छात्राः प्रेरणीयाः भवन्ति ते तत्र अत एव अस्माकं प्रादोशिकसभासु छात्रान् छात्रान् उद्दिश्य तेषां कृते कञ्चन विषयं निर्दिश्य न तु ग्रन्थभागं विषयं निर्दिश्य स विषयः भवता एवं प्रतिपादनीयः इति क्रमः सूच्यते तेन क्रमेण छात्राः प्रतिपादयितुम् अलं भवन्ति तस्मात् एवं क्रमेण शास्त्रार्थप्रशिक्षणं यदस्ति तत्तु केवलं सभायामेव भवितुमर्हति सभातः यथा तरणं नद्यामेव भवितुमर्हति नदीतः बहिः तरणं तरणाभ्यासः यथा न सम्भवति तथा शास्त्रार्थगोष्ठीष्वेव शास्त्रार्थप्रशिक्षणं भवति बहिः कुत्रापि न भवति तद्दृष्ट्या एतादृशसभानाम् आयोजनम् अत्यन्तापेक्षितम् इति अहं साधुवादैः वर्षेभ्यः अस्मिन् विद्यापीठे बहुत्र विद्यापीठेषु चलति अस्मिन् विद्यापीठेपि अयं क्रमः आरब्धः कृतः वर्तते परन्तु अत्र साफल्यं किञ्चित् अपेक्षितमस्ति अपेक्षितं साफल्यं द्विधा करणीयम् एकैकः विशिष्टाः अध्यापकाः अपि स्वयं ये च परिणताः ते तु कुर्वन्ति अपरिणतानामपि पूर्व अकृतपूर्व अकृतपूर्वाभ्यासानामपि अध्यापकानां तत्र अत्र कश्चन कदाचित् परिश्रमः स्यात् तेन वाक्शुद्धिः विचारशुद्धिः प्रतिपादनरीतिषु रीतौ शुद्धिः अवश्यं सम्पाद्यते बहुः कालात् एतादृश मठाधिपत्यं तावत् किमुच्यते शाप एव अस्माकं मठाधिपत्यं प्राप्तं मठाधिपतिरभवम् अतः मठाधिपतीनां को दोषः इत्युक्ते एकः गुणः अपि भवति दोषोपि भवति शास्त्रं विस्मरन्ति इति दोषः अनन्तरं शास्त्रं विस्मरन्ति इति गुणरूपेण प्रकाशयन्ति श्रीनिवासादयः कथमित्युक्ते एषः मठाधिपतिर्जातः अतः मठाधिपतेः समयो नास्ति समयाभावकारणतः शास्त्रार्थं कर्तुं न शक्नोति इति गुण एव इति गुणप्रकाशनं भवति अतः उभयथापि मठाधिपतीनां किञ्चित् सौकर्यं लभ्यते परन्तु अहम् आत्मानं गर्हामि इति मठाधिपतिरपि किं किं शास्त्रज्ञश्चेत् शास्त्ररतश्चेत् अवश्यं एतादृशेषु उपक्रमेषु तेन भागः स्वीकर्तव्यः तत्र आदर्शभूताः मम गुरुचरणाः ते सर्वदापि धर्मादिकार्येषु निरताः स्वाध्यायप्रवचनादिषु पूजादिषु निरताः तथापि स्वाध्यायप्रवचनेषु कदापि तैः विरतिः न स्वीकृता तदादर्शरूपेण स्वीकृत्य मयापि वर्तनीयमिति अहम् आत्मानं सर्वदा आत्मानमेव प्रेरयामि एतादृश अवसरः कश्चित् कदाचित् प्राप्यते मन्ये छात्रास्सन्ति इति हेतोः प्रगतवर्षेषु यदा आचार्यपेन्नामहोदयैः अहं प्रेरितः तदानीं कदाचित् ज्ञानत्व ज्ञानविवर्त्यत्वम् इति अद्वैतसिद्धौ मिथ्यात्वलक्षणं स्वीकृत्य कश्चन वाक्यार्थः मया उपस्थापितः तदानीं प्रायशः अङ्गुलिगण्याः केचन एव तत् वाक्यार्थगन्धुम् आस्वादयितुं शक्ताः इति मन्ये अतः तद्दृष्ट्या अत्र छात्राः सन्ति इति हेतोः अहमधिकं तादृशीं चेष्टां न करिष्यामि अपि तु अल्पारम्भः क्षेमकरः इति यथा आदर्शवाक्यार्थः इति श्रीनिवासेन उक्तम् आदर्शवाक्यार्थः इत्यस्य आदर्शः इत्यस्य अर्थः कथं करणीयं छात्रेण इति उपस्थापनीयं तर्हि अहं विद्वद्गोष्ठ्यां यथा विचारान् प्रस्तुवन्ति अतिदीर्घं विचारान् प्रस्तुवन्ति तथा यदि करिष्यामि तर्हि सः आदर्शोपस्थापनं न भवति छात्राणाम् आदर्शोपस्थापनं नाम अतिसंक्षिप्तैर्वचनैः अति सरलैश्च वाक्यैः कश्चन विचारः उपस्थापनीयः इति तात्पर्यं तत् मदर्थं सौकर्यमपि जातं तत् मम कृते सः उपकारोपि तादृशः जातः अतः तादृशमेव कञ्चित् अल्पं विषयं स्वीकृत्य किञ्चित् उपस्थापयामि तत्र आदौ
मया बहुत कालात् पूर्वं तर्कसंग्रह पठितः तर्कसंग्रहस्य आदौ अस्माकं पाठपरम्परायां तत्र केषाञ्चित् वाक्यानां शाब्दबोधवर्णनमपि क्रियते पुनश्च केषाञ्चित् पदार्थानां लक्षणपरिष्कारोपि कार्यते अतः न्यायशास्त्रस्य अयं क्रमः अतः शाब्दबोधविषयं न स्वीकरोमि बहु न स्वीकरोमि तत्र बहवो विषयाः सन्ति यद्यपि परमपरं चेति द्विविधं सामान्यम् इत्यत्र एकैकस्य पदस्य अर्थः कः कथं योजना करणीया तदनन्तरं समग्रः वाक्यार्थः कथं भवति तत्र समस्तवाक्यस्य कथम् अर्थः असमस्तस्य वाक्यस्य कथम् अर्थः विग्रहवाक्यस्य कथं योजना समस्तवाक्यस्य कथम् अर्थः तद्वैपरीत्येन कथं शाब्दबोधो जायते इत्यादयो विषयाः पाठनकाले कथञ्चिदपि नावगताः तदनन्तरकाले मया अवगताः इति अधुना स्मर्यन्ते अत्र तानपि विषयान् अहं न स्पृशामि परन्तु अत्यादौ पृथिवीलक्षणं निरूप्यते पृथिवीलक्षणं च गन्धवत्वं पृथिव्याः लक्षणं गन्धः अस्याम् अस्ति इति गन्धवती गन्धवती गन्धवत्याः भावः गन्धवत्वम् अर्थात् गन्धवत्याः पृथिव्याः धर्मः गन्धवत्वं भवति गन्धवत्वं पृथिव्याः असाधारणो धर्मः असाधारणधर्मः लक्षणमित्युच्यते असाधारणधर्मो नाम यश्च धर्मः लक्षे सर्वत्र वर्तते अलक्षेषु न वर्तते तादृशः धर्मः असाधारणधर्मः इत्युच्यते एवञ्च गन्धवत्वञ्च पृथिव्याम् असाधारणो धर्मः लक्षे पृथिव्यां सर्वत्र विद्यमानं गन्धवत्वम् अलक्षेषु पदार्थेषु जलादिषु न कथञ्चित् वर्तते तस्मात् पृथिव्याः असाधारणधर्मः अयं गन्धवत्वं पृथिव्याः लक्षणम् इत्युच्यते लक्षणञ्च लक्षेतरात् लक्ष्यं व्यावर्तयति एवञ्च व्यावर्तकः धर्मः भवति लक्षणम् एवञ्च व्यावृत्तिं सम्पादयति लक्षणस्य किं प्रयोजनम् इत्युक्ते व्यावृत्तिः व्यवहारो वा लक्षणस्य प्रयोजनम् इत्युच्यते व्यावृत्तिर्नाम भेदः अर्थात् इदम् अस्मात् भिन्नम् इति वैलक्षण्यबुद्धिः या वर्तते वैलक्षण्यबुद्धिरेव व्यावृत्तिः इत्युच्यते यथा पृथिव्याः पृथिवी तावत् जलादिभ्यः भिन्ना पृथिवीजलादिभ्यः कथं भिद्यते इति चेत् तत्र गन्धवत्वकारणेन विद्यते यतः गन्धवत्वं पृथिव्यामस्ति यतः तद्गन्धवत्वम् अन्यत्र व्यावृत्तं जलादिषु नास्ति पृथिव्यामेव अस्ति तस्मात् पृथिवी जलादिभ्यः भिद्यते इति व्यावृत्तिसम्पादनं गन्धवत्वेन क्रियते व्यवहारो वा इयं पृथिवीति व्यवहारः गन्धवत्वकारणेन क्रियते इत्येवं शास्त्राणाम् एवञ्च एतादृशस्य गन्धवत्वस्य असाधारणत्वं सम्पादनीयम् अर्थात् अलक्ष्यव्यावृत्तिः सम्पादने अलक्ष्येषु अवर्तमानत्वम् अस्ति इति दर्शनीयम् अन्यथा असाधारणत्वं न स्यात् तदर्थं यल्लक्ष्यं पृथिवी पृथिवीमतिरिच्य इतरेषु पदार्थेषु गन्धवत्वं नास्ति इति वक्तव्यं परन्तु कदाचित् पुष्पादसंयुक्ते जले गन्धवत्वं तावत् सामान्यैः अनुभूयते पुष्पादिसंयुक्ते जले गन्धवत्वम् अनुभूयते सुगन्धीदं जलं सुगन्धीदं कर्पूरादिसंयुक्ते जले सुगन्धितीर्थतीर्थजलं सुगन्धि इत्यनुभूयते तर्हि गन्धवत्वम् आयातं तर्हि जले गन्धवत्वम् अस्ति इत्यतः तत्र अतिव्याप्तिः लक्षणस्य अतिव्याप्तिर्वा अथवा इदं लक्षणमेव न भवति वा इति उभयथापि वक्तुं शक्यते एवञ्च कथं परिहरणीयम् इति चेत् गन्धवत्वं नाम गन्धः धर्मः गन्धः आधेयः पृथिवी अधिकरणं पृथिवी अधिकरणं पृथिव्याम् अधिकरणत्वमस्ति गन्धे आधेयत्वमस्ति आधेयत्वं नाम धर्मत्वम् एवञ्च गन्धनिष्ठम् आधेयत्वं पृथिवीनिष्ठञ्च अधिकरणत्वं यतः गन्धे गन्धः जले गन्धः पृथिव्यामस्ति एवञ्च पृथिव्यामित्यत्र पृथिवीनिष्ठा आधेयता सप्तम्याः अधिकरणता पृथिवीनिष्ठा अधिकरणता गन्धनिष्ठा च अधेयत यतः गन्धाधेयः वर्तते इति प्रयोगात् वर्तते नाम वृत्तिः तस्मात् अधेयत्वम्
एवञ्च गन्धनिष्ठा अधीयता पृथिवीनिष्ठा अधिकरणता तयोः परस्परं निरूप्यनिरूपकभावः परस्परम् आकाङ्क्षात् साकाङ्क्षयोर्धर्मयोः निरूप्यनिरूपकभावः अङ्गीकृतः एवञ्च गन्धनिष्ठ आधेयतानिरूपित अधिकरणता पृथिव्यामस्य अधिकरणतावत्त्वं पृथिव्याम् एवञ्च गन्धवत्त्वं नाम गन्धनिष्ठाधेयतानिरूपित अधिकरणतावत्त्वं पृथिव्यामस्ति इति पृथिव्यामस्ति परन्तु तदेव गन्धवत्त्वं गन्धनिष्ठाधेयतानिरूपित अधिकरणतावत्त्वं जले नास्ति किमर्थम् इत्युक्ते जले यद्यपि संयोगसम्बन्धेन गन्धो संयोगसम्बन्धेन नाम गन्धनिष्ठ अधिकरणता गन्धनिष्ठ अधेयतानिरूपित अधिकरणतावत्याः पृथिव्याः यः संयोगः जले अस्ति तेन धर्मसंयोगकारणतः धर्मः संयुक्त स्वसंयुक् स्वं गन्धः स्वसमवेत् अर्थात् एवं कर्तुं शक्यते स्वं स्वसमवायि संयुक्तत्वं हा स्वसमवायि संयुक्तत्वसम्बन्धेन स्वं गन्धः स्वसमवायि पृथिवी ससमवायि पृथ्वी संयुक्तं जलं ससमवायि संयुक्तत्वसम्बन्धेन पृथिव्या जले गन्धो गन्धः अनुभूयते परन्तु साक्षात् समवायसम्बन्धेन गन्धो नास्ति इत्यतः गन्धः केवलं पृथिव्यामेव समवायसम्बन्धेन अस्ति इत्यतः समवायसम्बन्धावच्छिन्न गन्धनिष्ठाधेयतानिरूपिताधिकरणतावत्त्वं पृथिव्यामेव अस्ति जले नास्ति पृथिव्याप्तिर्नास्ति इति एवम् उच्यते परन्तु किञ्चित् तत्र अधिकं गच्छामि गन्धनिष्ठाधेयता समवायसम्बन्धावच्छिन्न गन्धनिष्ठाधेयतानिरूपित अधिकरणतावत्त्वं गन्धेव आयाति इति प्रश्नः कथं गन्धे आयाति गन्धनिष्ठाधेयतानिरूपित अधिकरणतावत्त्वं स्वस्मिन् गन्धः स्वस्मिन् वर्तते वा इति नास्ति तत् किञ्चिदिव शास्त्रपरिष्कारः अत्र क्रियते एवञ्च तार्किकाः खलु वाचि अपि स्ववाचि अपि दोषं प्रदर्शयन्ति स्ववाचि स्वस्मिन्नेव स्वया स्वमेव निरूपिते वचने ते दोषं दर्शयित्वा परिष्कारं कुर्वन्ति गन्धनिष्ठ आधेयता तावत् धर्मः कुत्र अस्ति गन्धे अस्ति गन्धनिष्ठाधेयता गन्धे अस्ति एवञ्च गन्धनिष्ठाधेयता निरूपित अधिकरणं तन्निरूपिताधिकरणता गन्धे वायातम् एवञ्च गन्धः अधिकरणम् आधेयता धर्मी आधेयता निरूपिताधिकरणता गन्धेव अस्ति इत्यतः गन्धनिष्ठाधेयता निरूपिताधिकरणतावत्त्वं गन्धेव आयातं तस्मात् गन्धे पृथ्वीलक्षणस्य अतिव्याप्तिः कथमिति ज्ञातं वा गन्धनिष्ठाधेयता आधेयतानिष्ठाधेयता इति स्वीकृतः आधेयता गन्धे निष्ठाधेयता एवम् आधेयता गन्धे अस्ति तन्निरूपित अधिकरणता गन्धेव आयातं गन्धे पुनः आयाति आयातं तस्मात् अतिव्याप्तिः इति प्रश्नः समवायसम्बन्धः समवायेन नास्ति खलु इति प्रश्नस्य परन्तु गन्धनिष्ठाधेयता तत् समवायसम्बन्धावच्छिन्ना गन्धनिष्ठाधेयता वा समवायसम्बन्धावच्छिन्ना एव अस्ति समवायेन गन्धः समवायेन गन्धः इति पृथिव्यामस्ति तथापि समवायेन गन्धः इति पृथिव्यामश्चेत् अस्ति समवायेन पृथिवीनिरूपित अधिकरणता निरूपित अधेयता समवायसम्बन्धावच्छिन्ना या अस्ति तन्निरूपित अधिकरणतावत्त्वं गन्धे आयात्येव इति परिहारः कृतः अन्यथा परिहारः कर्तुं शक्यते समवायेन गन्धः गन्धे नास्ति इत्यतः समायसम्बन्धावच्छिन् अधेयतानिरूपितत्वं नास्ति इति वक्तुं शक्यते तथापि पृथिवीनिष्ठ अधिकरणता निरूपित अधेयता समायसम्बन्धावच्छिन्ना या अस्ति सा अधेयता गन्धे अस्त्येव तस्मात् गन्धनिष्ठाधेयता अधेयतानिरूप समायसम्बन्धावच्छिन् गन्धनिष्ठाधेयतानिरूपितत्वं पृथिव्याम् आयातमिति अति एवं वेगेन गच्छामि एवं वेगः कदाचित् आयाति किमर्थमित्युक्ते अभ्यासः पूर्वाभ्यासः छात्रावस्थायाम् एवमेव कृतम् एवञ्च परिहारः करणीयः परिहारः कथं क्रियते इत्युक्ते गन्धनिष्ठाधेयता यद्यपि धर्मरूपा वर्तते सा गन्धे अस्ति गन्धनिष्ठ गन्धे यदा स्वीक्रियते गन्धनिष्ठ अधिकरणता या अस्ति सा अधिकरणता गन्धनिष्ठाधेयतया निरूपिता भवति परन्तु लक्षणपरिष्कारः क्रियते गन्धनिष्ठाधेयता निरूपकाधिकरणतावत्त्वम् इति क्रियते यदा च एवं परिहारे क्रियमाणे धर्मिरूपायाः आधेयतायाः अधिकरणं यद्यपि गन्धः परन्तु तादृशधर्मिरूपायाः धर्मिरूपारूपया आधेयतया अधिकरणता न निरूप्यते तत्र इदानीम् अधिकरणता निरूपिका इत्युक्तं धर्मः धर्मस्यैव सा निरूपिका भवति न तु धर्मिरूपायाः आधेयतायाः निरूपिका
कथं धर्मी रूपत्वम् आयातं गन्धः अधेयतायाः इत्युक्ते अत्र प्रकृते यदा अस्माभिः गन्धनिष्ठा अधेयता निरूपक अधिकरणतावत्त्वम् इत्युक्तं तदानीं या एयम् अधेयता अस्ति सा गन्धे यदा भवति तदानीं धर्मी रूपाय भवति स्वयं अधेयरूपा भवति तस्मात् अधेयता स्वयं अधेयरूपा सती गन्धे अस्ति इत्यतः अधेयरूपायाः अधेयतायाः धर्मी रूपत्वात् तन्निरूपकत्वम् अधिकरणे अधिकरणतायां नायाति अतः गन्धनिष्ठाधेयता निरूपक अधिकरणतावत्त्वं गन्धे नास्ति अपि तु पृथिव्यामेव अस्ति इति एवं परिहारः शास्त्रे सूक्ष्मेक्षिकया क्रियते एवम् एकम् उदाहरणं दर्शितं मया तत्र जातिघटितलक्षणपर्यन्तम् अनुधावनं क्रियते गन्धनिष्ठाधेयता निरूपक अधिकरणतावत्त्वम् इत्येतावन्मात्रम् उक्तौ उत्पन्नं द्रव्यं क्षणम् अगुणं निष्क्रियं च तिष्ठति इति वैशेषिकाणां न्यायः प्रथमक्षणे कस्मिन्नपि द्रव्ये गुणः नास्ति गन्धोऽपि नास्ति पृथिव्यां गन्धनिष्ठाधेयता अधिकरणतावत्त्वं नास्ति अथवा यत्र येषु येषु पदार्थेषु गन्ध एव नास्ति उत्पन्नविनष्टघटे उत्पन्नविनष्टघटे पाषाणादिषु वज्रादिषु यत्र गन्ध एव नास्ति तेषु स्थलेषु कथम् इत्युक्ते तत्रापि जातिघटितलक्षणम् इति क्रियते अर्थात् जात्या जात्रेव अन्ततो गत्वा लक्षणं भवति जातिः जातिपरिचायकरूपेण गन्धवत्वम् उपयुज्यते जातिपरिचायकरूपेण गन्धवत्वम् अर्थात् गन्धनिष्ठाधेयतानि अधिकरणतावद्वृत्ति अधिकरणतावद्वृत्ति अथवा अधिकरणतासमनीयतजातिमत्वम् अधिकरणतासमनीयतजातिमत्वं गन्धवद्वृत्तिजातिमत्वं जातिमत्वं पृथिव्यां गन्धवद्वृत्तिजातिर्नाम पृथिवीत्वमेव अन्यत् किमपि न अथवा गन्धसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वं गन्धसमानाधिकरणद्रव्यत्वव्याप्य यथा केवलं जातिः इति स्वीक्रियते द्रव्यत्वादिकं सत्तादिकमपि भवति अतिव्याप्ति स्यात् तथा द्रव्यत्वव्याप्यजातिमत्वं क्रियते चेत् तदानीं पृथिव द्रव्यत्वसाक्षात् व्याप्यजातिमत्वम् इति क्रियते चेत् द्रव्यत्वव्याप्य इत्यत्रापि कलेशास्सन्ति अतः द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वम् इति परिष्कृत्य गन्धलक्षण पृथिवीलक्षणं निरूप्यते एवञ्च मया छात्राः न भायनीयाः एवं रूपेण परन्तु एतदहं कथयामि बहुः कालादनन्तरमपि अहम् एतान् विषयान् स्मृत्वा सानन्दं वक्तुं प्रभवामि चेत् तत्र कश्चन आनन्दः अस्ति इति ज्ञातः यद् आनन्देन क्रियते तत् इदानीं भवन्तः छात्रेषु अहं कथयामि भवन्तः एकवारं तरणकलां जानन्ति चेत् अथवा एकवारं सैकल् कथं चालनीया इति जानन्ति चेत् तदनन्तरं विस्मरणं कदापि न भवति दशवर्षानन्तरमपि पुनः सैकल् प्राप्य तदुपरि गत्वा भवन्तः अग्रे न गन्तुं शक्नुवन्ति तथा शास्त्रार्थकलापि एवमेव क्षणादूर्ध्वम् अतार्किकः भवति चेदपि सूक्ष्म यदा यथायथं वयं प्रविशामः तथा तथा कश्चन आनन्दः तत्र जायते आनन्देनैव विषयाः स्फुरन्ति वस्तुतः एतदर्थं मया कश्चन पूर्वं वाक्यार्थकरणीयः इति किमपि स्मृत्वा न स्थापितम् अस्मृतानां विस्मृतानाम् अस्मृतानां विषयाणां यथा मति उपस्थापनं कृतं तथापि शास्त्रज्ञाः अत्र स्वयमेव गृह्णन्ति इति हेतोः विशेषो नास्ति एतावदेव अहं कथयामि पुनश्च वस्तुतः अन्यो विषयः करणीयः चिन्तितं परन्तु समयाभावात् अहं न करिष्यामि हा एकं करिष्यामि समवायस्तु छात्राः अवगन्तुं शक्नुवन्ति एक पश्यन्तु समवायस्तु एक एव इति किञ्चन वाक्यं समवायस्तु एक एव इत्यस्य कोऽर्थः घटः एको न भवति वा घटोऽपि एक एव घटः एकः पटः एकः घटः एकः अयं घटः एकः अपरः घटः एकः एवं प्रत्येकं घटे एकत्वम् अस्ति एव एकत्वसङ्ख्या सर्वत्र अस्ति तस्मात् एकैकघटेपि एकत्वम् अस्ति चेत् समवायनिष्ठस्य एकत्वस्य घटादिषु विद्यमानस्य एकत्वस्य च को भेदः इति वक्तव्यम् अन्यथा समवायस्य एकत्वे कोऽपि विशेषो न भवति यथा घटे एकत्वं तथा समवायपि एकत्वं भवति नाना यथा घटाः नाना भवन्ति तथापि एकैकस्मिन् घटे एकत्वमस्ति तथा समवायाः अपि नाना भवितुमर्हन्ति तत्र एकैकस्मिन् समवाये एकत्वं भवितुमर्हति तर्हि कोऽयं विशेषः एकत्वं सङ्ख्यारूपं वा इति चेत् तत्र कश्चन विशेषः उच्यते एव कारणेन कश्चन विशेषः उच्यते स च स्वसजातीयवस्तुन्तरनिष्ठभेदप्रतियोगिता अनवच्छेदकत्वरूपम् अनवच्छेदकरूपम् अथवा अनवच्छेदक
अनविच्छेदकरूपम् एकत्वम् अत्र स्वीकरणीयम्। यद्यपि एकत्वम् अस्ति, एतादृशम् एकत्वं स्वसमा स्वसजातीय वस्तुन्तरिष्टभेदप्रतियोगिता अनवच्छेदकत्वरूपं वा अथवा अनवच्छेदकैकत्वरूपं वा वक्तव्यं। कोऽयं विशेषः? स्वम् इदानीं पश्यन्तु, यत्र घटौ द्वौ स्तः, प्रत्येकं घटे एकत्वं भवति। अयमपि घटः एकः, अपरोपि घटः एकः, घटात् द्वौ स्तः, घटौ द्वौ स्तः। तत्र एकस्मिन् घटे स्वसजातीय स्वसजातीय वस्तुन्तरिष्ट भेदप्रतियोगिता भेदप्रतियोगिता अवच्छेदक धर्मः प्रथमघटे भवति। यथा स्वं धर्म स्वीकर्तव्यं खलु, स्वं घटत्वमेव स्वीकर्तुं शक्यते। स्वं घटः, स्वं प्रथमो घटः, स्वसजातीयः स्वसजातीय वस्तु इत्युक्ते घटान्तरम्, तन्निष्ठः यः भेदः, एतस्मात् सः घटः भिद्यते इति भेदः। भेदप्रतियोगिता प्रथमघटे, भेदप्रतियोगितायाम् अवच्छेदकं भवति तद्गतम् एकत्वम्, अनवच्छेदकं भवति तद्घटम् एकत्वम् अवच्छेदकं भवति। इत्यतः यत्र द्वौ घटौ तत्र यदेकत्वं तत् स्वसजातीय वस्तुन्तरिष्ट स्वधर्मिसजातीय वस्तुन्तरिष्ट भेदप्रतियोगिता अवच्छेदकत्वमेव एकत्वम् आयाति। इत्यतः तादृशम् एकत्वं प्रकृतेन भवति। समवाये तावत् यदेकत्वमस्ति तत्तु स्वाश्रयसमानजातीय वस्तुन्तरिष्टभेदप्रतियोगिता अनवच्छेदकं भवति। कथं भवति? यत् समवाये एकत्वमस्ति तत् सजा तादृशधर्मी सजातीयधर्मी नाम समवायान्तरं नास्ति। अतः तद्वस्तुन्तरं तावत् किं स्वीकर्तव्यं? घटादिस्थाने स्वीकर्तव्यं। तादृशघटनिष्ठभेदप्रतियोगिता भेदप्रतियोगितायां समवायत्वम् अतः समायनिष्ठैकत्वम् अवच्छेदकं न भवति इत्यतः स्वसजातीयवस्तुभेदप्रयोगिता अनवच्छेदकत्वम् आयाति इति। एवं रूपेण परिष्कारैः निष्कृष्टं यद्रूपं दर्श्यते तद्रूपम् अव्यावृत्तम् असाधारणञ्च रूपं भवति। तेनैव शास्त्रनिष्कर्षो जायते। यथा गणितादिषु विषयेषु निष्कर्षः सम्पाद्यते, तथा न्यायादिविषयेष्वपि एवं वाक्यार्थ करणेन निष्कर्षः सम्पाद्यते। एतादृशनिष्कर्ष एव अस्माकम् अभिलषितः। अत एव वाक्यार्थक्रमे त्रिविधः वाक्यार्थः भवति। एतावदुक्त्वा अहम् उपसंहरामि। वाक्यार्थ नामानि सन्ति, बहूनि नामानि। विद्वद्गोष्ठी इत्युच्यते, शास्त्रगोष्ठी इत्युच्यते, वाक्यार्थगोष्ठी इत्युच्यते। ईषद् भेदः मया लक्षितः। वाक्यार्थः इति कुत्र उच्यते चेत् ते वाक्यन्नाम शास्त्रवाक्यम्, यथा सूत्रं भाष्यम् इति वा, एवञ्च सूत्रं वा भाष्यं वा स्वीकृत्य, भाष्यपङ्क्तिं वा सूत्रपङ्क्तिं वा स्वीकृत्य तत्र मान्त्रवर्णिकमर्थम् अथवा तत्र एकैकस्यापि पदस्य अर्थं वर्णयित्वा पदार्थानां योजनं कृत्वा अयं वाक्यार्थः निष्कृष्टः इति यत्र उच्यते। यथा पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना इति क्रमेण व्याख्यानं यत्र क्रियते एकं यथा व्याकरणशास्त्रेषु वाक्यार्थे एव क्रियते। किमर्थम्? एकं सूत्रं स्वीकृत्य अत्र त्रिपदात्मकमिदं सूत्रम् एकैकस्य पदकृत्यमपि उच्यते। एकैकस्यापि पदस्य कृत्यम् उक्त्वा प्रयोजनमपि उक्त्वा, कृत्यं नाम प्रयोजनम् उक्त्वा एवं रूपेण अयं वाक्यार्थः सम्पन्नः, अत्र समन्वयः, इदं लक्ष्यम् इदमलक्ष्यम् इति व्यवस्थापनं कृत्वा समग्रस्य वाक्यार्थस्य नाम वाक्य प्रतिपादित अथवा वाक्यतात्पर्यभूतस्य अर्थस्य उपस्थापनम्। एतत् वाक्यार्थः। शास्त्रार्थः नाम किञ्चित् विलक्षणः। तत्र शास्त्रस्य तात्पर्यविषयीभूतः अर्थः वर्णनीयः। अखण्डः एकम् अखण्डं तत्त्वं स्वीकृत्य यथा परमाणुवादः इति एकं वादं स्वीकृत्य भवद्भिः समग्रः शास्त्रार्थः वक्तव्यः, तत् अधिकरणार्थः वक्तव्यः, न तु सूत्रार्थः। अधिकरणार्थः वक्तव्यः, तत्र पूर्वपक्षः भवति, उत्तरपक्षः भवति, तयोः युक्तिविशेषाः भवन्ति। एवञ्च यथाशास्त्रं यथाधिकरणं यथा प्रकरणम् उपवादितस्य विषयस्य उपपादनं समर्थनं यत्र क्रियते तत्र विक्षिप्तानां विषयाणां सङ्ग्रहणपूर्वकं क्रियते तर्हि शास्त्रार्थः इत्युच्यते। वाक्यार्थः भिन्नः, शास्त्रार्थः भिन्नः। व्याख्यापद्धतिः वाक्यार्थः। शास्त्रविषयस्य कस्यचित् विक्षिप्तस्य विषयस्य सङ्ग्रहणपूर्वकं निरूपणं यदस्ति तत् शास्त्रार्थः। तृतीयः वादकथा। वादकथायां तावत् स्वपज्ञानां नूतनविषयाणामपि उपस्थापनं। शास्त्रकारः यद्यपि कांश्चन
अर्थान् वर्णयति तेषु अर्थेषु यदि अनुचितं किञ्चित् भाति चेत् अनौचित्यं प्रतिपाद्य अथवा औचित्यं प्रतिपाति चेत् अनौचित्य अथवा विरोधादिकं सम्पाद्य विरोधादिकम् अनन्तरं निवार्य यत्र पुनः प्रतिष्ठापनं क्रियते तद् वादकथा इत्युच्यते तत् सन्देहादिवारणं भवति एवञ्च वाद प्रष्टप्रतिपष्टरूपेण विषयाणाम् उपस्थापनं तद् वादकथा इत्युच्यते तत्र सोपज्ञविषयाः अपि तत्र अर्हन्ति एवञ्च वाक्यार्थः यथावत् शास्त्रवाक्यापद्धतिः शास्त्रार्थः विक्षिप्तसङ्ग्रहात् क्वापि क्वाप्युक्तस्य उपपादनात् अनुक्तकथनात् क्वापि इति क्रमेण शास्त्रार्थवर्णनं तृतीयं वादकथा तदानीं विद्वद्गोष्ठी भवति एवञ्च विद्वद्गोष्ठीपर्यन्तं वादकथानिरूपणपर्यन्तं भवद्भिः गन्तव्यं तादृशं लक्ष्यम् उपस्थाप्य अधुना वाक्यार्थः क्रियतां शनैः शनैः शास्त्रार्थः क्रियतां तदनन्तरं वादकथायां भागः स्वीक्रियताम् इति क्रमेण भवन्तः अग्रेसरा भवन्तु अत्र अस्माकम् अभिलषितम् एतावदेव यथा भवन् पश्यन्तु वयं बहु कार्याणि कुर्मः परन्तु बहुषु कार्येषु कृतेष्वपि यथा एतादृशशास्त्रविचार रमणीयतायाः अनुभवः सः कुत्रापि अन्यत्र न भवति अतः शास्त्रबुद्धि शास्त्रवाक्यार्थकरणेन बुद्धिनैषित्यमपि आयाति तत्र सन्देहः अभवत् तत्र मम गुरुजनाः बहवः बहुत्र मया तेषाम् अन्येषु विषयेषु यत्र यथा उच्यते कालिदासेन उच्यते किञ्च तत्र अपाठितेषु विषयेष्वपि कुशलाः भवन्ति इति स्त्रीषु उच्यते धर्मणा उच्यते तेन तथा अस्माकमपि अपाठितेषु विषयेषु बुद्धिनैषित्यं यदि अपेक्षितं तर्हि शास्त्र अहं भवत्सु छात्रेषु निवेदयामि अवश्यमेव अत्र व्यापारः क्रियतां शास्त्रार्थपद्धतौ व्यापारः क्रियताम् असङ्कल्पितेषु अरूषितेषु विषयेष्वपि भवतां स्वयमेव बुद्धिनैषित्यम् आयाति तत्र तादृशं सामर्थ्यम् अहमपि आत्मनि अनुभवामि तत् कुत्रापि तत् सामर्थ्यं नाधिगतं तत् अत्रैव शास्त्रार्थगोष्ठीष्वेव असकृत् प्रवेशेनैव कदाचित् श्रवणमात्रेण कदाचित् वाग्व्यापारेण मया यत् सामर्थ्यम् अधिगतं तद् अन्यत्रापि उपयुज्यते अतः यदवश्यं भवद्भिः एतत् कार्यं करणीयम् अस्माकं गुरुकुलस्य अध्यापकेषु छात्रेष्वपि निवेदनं यत् औट्कम् इत्युच्यते खलु वर्षानन्तरम् अस्माकं छात्राणां किं फलितम् इदं फलितं शास्त्रार्थ ते प्रथमवर्षे वाक्यार्थं कुर्युः द्वितीयवर्षे शास्त्रार्थान् कुर्युः तृतीयवर्षे वादकथां कुर्युः तथा तेषां प्रगतिः विकासः स्यात् तद्दृष्ट्या भवन्तः कार्यरताः भवन्तु इति आत्मनः हृद्गतं किञ्चित् निवेद्य विद्वद्वरेषु अत्रत्येषु आचार्येषु पुनरेकवारम् अहं यान् चेष्टां वाक्चेष्टां कृतवान् तत्र कदाचित् दोषाः भवन् चेत् मर्षन्तु इति उक्त्वा आत्मनः व्याघ्रव्यापारं विरमामि धन्यवादः धन्यवादाः आचार्य भवताम् इदं भाषणं वाक्यार्थः शास्त्रार्थः सर्वोपि अत्रैव सर्वेषामपि अत्र लक्षणं यदुच्यते यदुक्तं तद् भवतां भाषणे एव दृश्यते वाक्यार्थस्य शास्त्रार्थस्य तु विशिष्य यद् आचार्यैः लक्षणमुक्तं तल्लक्षणं भवतां भाषणे एव दृश्यते इति अयम् आदर्शवाक्यार्थः इति नाम्ना एव नास्ति इदं सार्थकमिति अहं चिन्तयामि अत्र धन्यवादाः भवताम् उपस्थित्या वयम् अत्यन्तम् उत्सुकाः इदानीम् इतः परम् अग्रेपि इतोपि अवश्यं भवदुक्तरीत्या अग्रे कदाचित् वादकथायाः कदाचित् निर्वहणं सम्भवति वा छात्रैः इति तदर्थम् अवश्यं यत्नः विधीयते अधुना अस्माकं छात्रः चिन्मयमुञ्जे अपि किञ्चित् न्यायबोधनीम् अनुसृत्य रूपलक्षणस्य वाक्यार्थं कर्तुं सहते अतः आचार्यैः यदि शक्यते तर्हि स्थातुं तर्हि तस्यापि वाक्यार्थं वाक्यार्थः श्रूयते चेत् महान् सन्तोषः भवति चिन्मयः एवम् तत्र
बालार्कभ्रमरनीरजलं भस्मांगरागोज्वलं शान्तं नादविलीनचित्तपवनं शार्दूलचर्माम्बरं ब्रह्मज्ञैः सनकादिभिः परिवृतं सिद्धैः समाराधितं आत्रेयं समुपास्महे हृदिमिव ध्येयं सदा योगिभिः श्रीसद्गुरुं च यतिरूपधरं ह्यनन्तं सच्चित्सुखं बुधिहरिषमयं दयाभिः भक्तिप्रियं भजत दुःखहरं त्र्यधीशं श्रीवासुदेव गुरुदत्तमहं नमः। मत्सभाये साध्यक्षाये अद्य अहं न्यायबोधि अनुसारेण रूपलक्षण तर्कसंग्रहे रूपलक्षणम् इति विषयम् अधिकृत्य किञ्चित् विवक्षामि। तत्र मूलग्रन्थे तु रूपलक्षणम् एवं दृश्यते यत् चक्षुर्मात्रग्राह्यो गुणो रूपम् इति। तत्र चक्षुर्मात्रग्राह्यत्वं नाम चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वे सति चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववत्वे सति गुणत्वम् इति। यथा नीलो घटः इत्यत्र घटे विद्यमानस्य नीलरूपस्य चक्षुरिन्द्रियेण ग्राह्यमानत्वात् चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्वं चक्षुर्भिन्नेन्द्रियेण चक्षुर्भिन्नत्वगिन्द्रियेण अग्राह्यमानत्वात् चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववत्वं तथैव गुणत्वाच्च चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्व विषयत्वे सति चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववत्वे सति गुणत्वम् इति रूपस् इति रूपलक्ष इत्यस्य रूपलक्षणस्य चक्षु घटे विद्यमाने नीलरूपे समन्वयः। पुनः उक्त लक्षणे विद्यमानानां पदानां अतिव्याप्ति अव्याप्ति असम्भवादि असम्भवदोषाणां असंभवदोषाणां वारकतया सार्थक्यम् इत्यत्र लक्षणे लक्षणस्थपदानि परीक्षते। तत्र लक्षणे दलत्रयं वर्तते चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वं चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षविषयत्वाभाववत्वं गुणत्वं चेति। आदौ तावत् किमर्थं गुणत्वोपादानम् इति चेत् यदिन्द्रेण या व्यक्तिर्गृह्यते तेनैव इन्द्रेण तन्निष्ठा जातिः तदभावश्च गृह्यते इत्यतः जाति अभाव इत्यतः चक्षुरिन्द्रियेण ग्राह्यमानेन रूपेण सह तन्निष्ठा या रूपत्वजातिः तदभावश्च गृह्यते अतः जाति अभावयोः अतिव्याप्तिवारणाय गुणत्वम् इति पदस्य प्रयोजनम्। पुनः चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षविषयत्वाभाववत्त्वम् इति किमर्थम् इति चेत् सङ्ख्यापरिमाणादयः ये गुणाः ते चक्षुरिन्द्रियेणापि गृह्यन्ते अतः चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वे सति गुणत्वम् इति लक्षणत्वात् सङ्ख्यादेः अतिव्याप्तिः तथैव चक्षुर्भिन्नत्वगिन्द्रियेणापि सङ्ख्यादेः ग्राह्यमानत्वात् तेषु चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षविषयत्वम् अस्ति इत्यतः चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षविषयत्वाभाववत्त्वम् इत्यनेन तेषु अतिव्याप्तिः निवार्यते। पुनः चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वम् इति किमर्थम् इति चेत् गुरुत्वादयः केचन अतीन्द्रियाः गुणाः अतीन्द्रिय नाम इन्द्रियसामान्यजन्यप्रत्यक्षविषयत्वम् नाम एतेषां गुणानां अत्र एतेषां गुणानां ग्रहणं केवलं केनापि इन्द्रेण न भवति अतः चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षविषयत्वाभाववत्त्वे सति गुणत्वम् इति लक्षणे सति तेषु अतिव्याप्तिः अतः तद् निवारणाय चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वम् इति पदस्य प्रयोजनं यतोहि तेषाम् अतीन्द्रियत्वात् ते केश इन्द्रियसामान्यजन्यप्रत्यक्षत्वं तेषु नास्ति इत्यतः चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वं तु तेषु सुतरां नास्ति अतः अतिव्याप्तेः निवारणं। पुनः अनेन चक्षुरिन्द्रियजन्यप्रत्यक्षविषयत्वे सति चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षविषयत्वाभाववत्वे सति गुणत्वम् इति लक्षणं सम्भवति। तर्हि अत्र लक्ष चक्षुरिन्द्रियजन् चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षविषयत्वाभाववत्वम् इति लक्षणे इति इत्यस्मिन् पदे यत् यत् चक्षुर्भिन्नेन्द्रियं
तस्य पर्यवसानं तु केवलं प्रतिन्द्रिय एव भवति यतो हि संख्या परिमाणादयः ये चक्षुर्विन्द्रियजन्य प्रत्यक्ष विषयाः ते केवलं ये चक्षुरिन्द्रियं विहाय केवलं त्वदिन्द्रियेणैव गृह्यन्ते। अतः उक्तस्य लक्षणस्य चाक्षुष प्रत्यक्ष विषयत्वे सति वाच प्रत्यक्ष विषयत्वा भाववत्त्वे सति गुणत्वं इत्यपि लक्षणं कर्तुं शक्यते। पुनः एवं लक्षणे अपि उक्तस्य लक्षणस्य प्रभाकर संयोगादौ अतिव्याप्तिः इति अत्र आशंका कथम इति चेत् प्रभायाः ज्ञानं तु केवलं अथवा प्रभायाः ग्रहणं तु केवलं चक्षुरिन्द्रियेण भवति न तु त्वगिन्द्रियेण। अतः प्रभायाः चक्षुर्मात्रग्राह्यत्वात् त्वगिन्द्रियेण चक्षुर्मात्रग्राह्यत्वात् प्रभाग्रसंयोगो अपि संयोगोपि चक्षुर्मात्रग्राह्यः। अतः तथैव संयोगस्य गुणत्वाच्च चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्वे सति चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववत्त्वे सति गुणत्वम् इत्यस्य लक्षणस्य प्रभाकरसंयोगादौ अतिव्याप्तिः इति चेत् न, यतोहि गुणपदस्य विशेषगुणपरत्वात् एवं सति लक्षणं भवति चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्वे सति चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववत्त्वे सति विशेषगुणत्वम्। तर्हि रूपं गन्धो रसस्पर्शः स्नेहः सांसिद्धिको द्रवः बुद्ध्यादि भावनान्ताश्च शब्दो वैशेषिको गुणः इति श्लोकानुसारेण संयोगस्य सामान्यगुणत्वात् तेषु अतिव्याप्तिः निवार्यते। तथैव संख्यादीनामपि सामान्यगुणत्वात् तेषु अपि अतिव्याप्ति निवार्यते इत्यतः चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववत्त्वम् इति पदं व्यर्थम् इति चेत् न, यतोहि जलगत सांसिद्धिक द्रवत्वस्यापि विशेषगुणत्वात् चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्वाच्च उक्तस्य लक्षणस्य तेषु अतिव्याप्तिः इत्यतः तन्निवारणाय चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववत्त्वम् इति पदस्य प्रयोजनम्। पुनः अतः अनेन लक्षणं सिद्ध्यति यत् चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्वे सति चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववत्त्वे सति विशेषगुणत्वम् इति। एतस्यैव अधुना लक्षणान्तरं क्रियते यथा चक्षुर्मात्रग्राह्य जातिवद्गुणत्वम् इति, नाम चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्ववति चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वाभाव विषयाभाव चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्ववति चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वाभाववति च या जातिः तादृशे जातिमत्वे सति गुणत्वम् इति। अनेन प्रभाकरसंयोगादौ अपि अतिव्याप्तिः निवार्यते यतोहि संयोगस्य चक्षुर्भिन्नत्वगेन्द्रेणापि ग्राह्यमानत्वात् तत्र चक्षुर्मात्रग्राह्यत्वं नास्ति। तथैव तेषु विद्यमाना या संयोग तस्मिन् विद्यमाना या संयोगत्वम् इति जातिः सा अपि यदिन्द्रेण या वृत्तिर्गृह्यते तेनैव इन्द्रेण तन्निष्ठा जाति तदभावश्च गृह्यते इति न्यायेन त्वगिन्द्रेण गृह्यते अतः अतिव्याप्तेः निवारणम्। पुनः अत्र आशंका यत् पूर्वं गुणत्वम् इति पदं गुणत्वम् इति पदं रूपत्वादि जातेः अतिव्याप्तिवारणाय निवेशितम्। तर्हि अत्र रूपत्वादि जातेः जातिमत्वाभावादेव जातिघटितलक्षणे तत्र न अतिव्याप्तिः इत्यतः गुणत्वम् इति पदं किमर्थम् अथवा गुणत्वम् इति पदं व्यर्थम् इति चेत् न, यतोहि चक्षुर्मात्रग्राह्या
या सुवर्णत्वा सुवर्णत्वा सुवर्णत्वादि जाति तादृशे जाति मध्ये सुवर्णादौ अति व्याप्तिः अतः तन्निवारणाय अतः तन्निवारणाय गुणत्वम् इति पदस्य प्रयोजनम् अनेन रूपस्य लक्षणद्वयं सम्भवति चक्षुरिन्द्रियजन्य प्रत्यक्ष प्रत्यक्ष विषयत्वे सति चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववत्वे सति विशेषगुणत्वम् इति एकं तथैव चक्षुरिन्द्रियजन्य प्रत्यक्ष विषयत्ववति चक्षुर्भिन्नेन्द्रियजन्य प्रत्यक्ष विषयत्वा भाववती तया जाति तादृशे जातिमत्वे सति गुणत्वम् इति अपरम् इत्युक्त्वा विरमामि धन्यवादः साधुवादाः तत्र द्विविध द्विविधलक्षणमर्थं कृतं तत्र लक्षणद्वैविध्ये किं बीजं तत्र तावत् एकत्र जातिरस्ति अपरत्र केवलं वस्तुगत्या न्यायबोधिन्यनुसारेण तु तत्र बीजं तथा स्पष्टं नोक्तं किन्तु तत्र परमाणुगत परमाणौ अपि समन्वयस्य उपपादनार्थं यतः परमाणुः इन्द्रियवेद्यो न भवति इत्यतः चक्षुर्ग्राह्यत्वघटितं लक्षणं तत्र न सिध्यति इत्यतः जातिघटितलक्षणं पर्यन्त अनुधावनं कृतम् अत्र अनेन तु न्यायबोधिनीम् अनुसृत्यैव प्रायः तावत्पर्यन्तमेव पाठितम् साधु चिन्मय सम्यक् उक्तं धन्यवादः आचार्य एवं तर्हि अनेनैव अल्पारम्भः क्षेमकरः इति अत्र अस्माभिरपि एकघण्टापर्यन्तं सभा चालनीया इति पूर्वं चिन्तितम् अत्र इदानीं प्रायः समयः समाप्यते अतः उपस्थितेभ्यः सर्वेभ्यः अपि सभापक्षतः पुनः पुनः धन्यवादान् व्याहरामि एवं विशिष्य तत्र कुलगुरुभ्यः एवं तन्नामहाभागेभ्यः पाण्डेमहाभागेभ्यः सर्वेभ्यः अपि अध्यक्षेभ्यः विभागाध्यक्षेभ्यः अपि कार्तज्ञं विनिवेद्य धन्यवादाञ्च व्याहृत्य इमां सभां अत्रैव समापयिष्यामः धन्यवादाः आचार्य।